ॐ श्रीगणेशाय नमः। श्रीहनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनि श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनि श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्ष्यामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनि श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनि श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनि श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु शक्तिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा। रक्षामि मां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु फालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः सुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तदा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियस्तुतिः। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धो महाबली पातु भुजो सङ्कटमोचनः। करो विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटी पातु सक्थिनी राक्षसेन्द्रजित्। उरुपुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तस्य सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजन्मदः। एतां रुद्रबलोपेतां रक्षां यः सुकृती पठेत् स दीर्घायुसुखी पुत्री बलवान् बुद्धिमान् भवेत्।